ोः सम्भाषणम् अहो एषः भवत्याः पुत्रः सम्यक् गायति खलु गच्छति किम् नैव तस्य भगिनी गृहे अभ्यासं करोति सः श्रद्धया शृणोति अतः गायति अहं सङ्गीतं बहु इच्छामि कक्षां गच्छतु इत्युक्ते मम पुत्री न शृणोति एव किन्तु चलचित्रगीतानि सदा शृणोति मम गृहे सर्वेपि सङ्गीतप्रियाः अतः सर्वदा भक्तिगीतानि भावगीतानि भजनानि सर्वाणि अपि श्रिणोमह मम गृहे अहम् एका एव गीतम् श्रिणोमि अन्ये सर्वे वार्तां श्रणवन्ति चलचित्रगीतानि श्रणवन्ति तव देव गृहे अस्माकं वचनानि कीर्तिन श्रणवन्ति